विट्टलकवचं सूत उवाच शिरो मे विठ्ठलः पातु कपोलौमुद्गरप्रियः नेत्रयोर्विष्णुरूपी च वैकुण्ठो घ्राणमेव च मुनिस्सेव्यो मुखं पातु दन्तपङ्क्तिं सुरेश्वरः विद्यादीशस्तु मे जिह्वां कण्ठं विश्वेश वन्दितः व्यापको हृदयं पातु स्कन्दौ पातु सुखप्रदः भुजौ मे निर्गरिः पातु करौ च सुरनायकः मद्यं पातु सुरादीशो भिं पातु सुरालयः सुरवन्द्यकटिं पातु जानुनी कमलासनः जङ्गे पातु कृषिकेश पादौ पातु त्रिविक्रमः अखिलं च शरीरं मे पातां गोविन्दमाधवौ अकारो व्यापको विष्णोर् अक्षरात्मक एव च पावकस् सर्वपानाम् अकारायणमो नमः तारकस्सर्वभूतानां धर्मशास्त्रेषु गीयते पुना तु विश्वभुवनं तम् नमो नमः मूलप्रकृतिरूपाया महामाया च वैष्णवी तस्या बीजेन संयुक्तो यकारायणमो नमः वैकुण्ठाधिपतिस्साक्षात् वैकुण्ठपददायकः वै समायुक्तो विकारायणमो नमः स्नातः सर्वेषु तीर्थेषु पूतो यज्ञाधिकर्मसु पावनो द्विजपङ्क्तीनां टकारायणमो नमः वाहनं गरुडो यस्य भुजङ्गशयनं तथा वामभागे च लक्ष्मीश्च लकारायणमो नमः नारदादिसमायुक्तं वैष्णवं परमं पदं लभधे मानयो नित्यं वैष्णवं धर्ममाश्रितः व्याधयो विलयं यान्ति पूर्वकर्मः समुद्भवाः भूतानि च पलायन्ते मन्त्रोपासकदर्शनात् इदं षडक्षरं स्तोत्रं यो श्रद्धयान्वितः विष्णुसायुज्यमाप्नोति सत्यं सत्यं न संशयः इति श्रीपद्मपुराणे सुदसौनकसंवादे श्रीविठ्टलकवचं सम्पूर्णम्